महास्मत्परमगुरुभ्यो नमः स्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः स्मद्गुरुपरम्परायै नमो नमः। श्रीवेङ्कटशङ्करशैलनाथं श्रीदेवराजङ्घटिकाद्रिसिंहं कृष्णेन साकं विधिराजमीडे स्वप्ने दृष्टान् मम देशिकेन्द्रान् यतीश्वरं प्रणम्याहं वेदान्तार्यं महागुरुं करोमि बालबोधार्थं यतीन्द्रमददीपिकाम्। यतीन्द्रमददीपिकायां द्वितीयोऽवतारः तत्र व्याप्यनिरूपणम्। व्याप्यव्यापकयोः स्वरूपं पूर्वं प्रतिपादनीयम्। व्याप्तिः नियमः, नियतः हेतोः नियमः। तर्हि व्याप्यः कः इति चेत् व्याप्यः नाम साधनम्, व्यापकः नाम साध्यः। तन्निरूपयति अत्र तस्य व्याप्यस्य लिङ्गस्य प्रकारमपि निरूपयति। यतोहि सिद्धान्तेतराः वेदान्तिनः एवञ्च तद्भिन्नाश्च अन्ये केचन लिङ्गस्य विषये, हेतोः विषये विप्रतिपत्तिं धारयन्तः, तत्प्रकारविषयेपि अन्यथा उपपादनादिकं कुर्वन्ति। अतः सिद्धान्तानुगुणं तदीयं स्वरूपं प्रकारादिकं च इत्थम् इति निरूपयितु कामः व्याप्यस्य निरूपणं करोति। तत्र पङ्क्तिः, व्याप्यं साधनं लिङ्गमित्यनर्थान्तरं तस्य द्वे रूपे अनमित्यङ्गभूते व्याप्तिः पक्षधर्मता चेति। पञ्चरूपाण्यपि सन्ति, तानि च पक्षधर्मत्वं सपक्षेसत्वं विपक्षाद्व्यावृत्तिः अबाधितविषयत्वम् असत्प्रतिपक्षत्वं चेति। शिषाधयुषितधर्मविशिष्टो धर्मीपक्षः यथा अग्निमत्वादिसाधने पर्वतादिः, शिषाधयुषितधर्मसजातीयधर्मवान् सपक्षः यथा महानसादिः, साध्यतज्जातीयशून्यो विपक्षः यथा महाह्रदादिः। प्रबलप्रमाणेन पक्षे निश्चितसाध्याभाववत्त्वं बाधितविषयत्वं यथा महाह्रदो अग्निमानित्यादिः, तदभाववत्त्वाम् अबाधितविषयत्वं समबलतया प्रतीयमानप्रमाणोपरोधाभावो असत्प्रतिपक्षत्वम्। व्याप्यं नाम साधनम्। साधनमिति चेत् लिङ्गं। व्यापको नाम साध्यः, नाम अग्न्यादिः इत्यर्थः। येन हेतुना यस्य साधनं क्रियते सः साध्यः। यः हेतुः तदेव लिङ्गम्। लिङ्गम् इत्यनेनैव ज्ञायते हेतुः इति। कस्य हेतुः? साध्यज्ञानस्य कृते हेतुः। वह्निज्ञानं धूमरूपहेतोः कारणेनैव भवति। हेतुं जानाति चेत् साध्यम् अवगन्तुं प्रवर्तते व्याप्त्यादिना। एते तर्हि इदं लिङ्गम् इति चेत् तस्य रूपद्वयं, तदीयं स्वरूपम् इत्थं पक्षसत्त्वं विपक्षा असत्त्वं। लिङ्गं हेतुः पक्षे भवेत्। यथा पर्वतरूपे पक्षे वह्नेः साध्यरूपेण गृह्यमाणे हेतुः लिङ्गं धूमः तत्र भवति। पक्षे भवेत्, यत्र साध्यः साध्यते सः पक्षः, तत्र हेतुः भवेत्। तत्र हेतुरस्ति चेदेव पक्षे साध्यस्य साधनं शक्यम्।
हेतुः महानसे अस्ति इति कृत्वा पर्वते वह्नेः साधनं न हि सर्वथा शक्यं, वह्निः साध्यरूपेण साधयितुं न शक्यते। अतः पक्षसत्वं हेतोः धूमस्य प्रथमं स्वरूपं। द्वितीयं स्वरूपं हेतुः धूमः विपक्षेन भवेत्। को नाम विपक्षः? निश्चितसाध्य अभाववान् विपक्षः इति नैयायिकाः अपि ब्रुवन्ति। तदेव वयमपि सर्वेपि अङ्गीकुर्मः। नाम साध्य अभावः यत्र निश्चितः सः विपक्षः। साध्यः इदानीं प्रकृते वह्निः, वह्नेः अभावः निश्चितः कासारे, महाकृते, कूपे, यत्र जलमस्ति तत्र वह्नेः अभावः निश्चितः, स एव विपक्षः। विपक्षे हेतुः न भवेत्। अनेन किमभूत्? हेतोः रूपद्वयं, नाम तदीयं स्वरूपं लक्षणरूपेण स्वीकर्तुं विद्यमानं स्वरूपं, लिङ्गम् इति चेत् पक्षे भवेत्, विपक्षे न भवेत्। तदेव पक्षसत्त्वं, पक्षे सत्ता विद्यमानता, विपक्षे असत्त्वम् असत्ता अविद्यमानत्वम् इत्यर्थः। विपक्षे न भवेत्, सपक्षे भवेत्। तत् रूपद्वयं कस्य? लिङ्गस्य हेतोः इति। तस्यैव लिङ्गस्य केवलं रूपद्वयमिति न, पञ्चरूपाण्यपि वर्तन्ते इत्येवं रूपेण अङ्गीकृत्य उपपादयन्ति। एतद्रूपद्वयेन सह अन्यरूपत्रयं, तदेव इत्यर्थः। तदेव अत्र अनिमित्यङ्गभूते व्याप्तिः पक्षधर्मता च। हेतोः पक्षे सत्त्वं, विपक्षे असत्त्वं भवितव्यं चेत् तस्मिन् मूलभूतम् एकं स्वरूपं भवेत्। तत् किम् इति चेत् हेतोः व्याप्तिर्भवेत्। केन सह? व्यापकेन सह। नाम यस्य साध्यरूपेण साधयितुं प्रवृत्तिः तेन सह, वह्नेः साध्यरूपेण साधयितुं प्रवृत्तिः, अतः तेन सह हेतोः धूमस्य व्याप्तिर्भवेत्। यथा व्याप्तेः अनुकरणं, यत्र यत्र धूमः तत्र तत्र वह्निः, यथा महानसम् इत्येवं रूपेण यदुच्यते तत्। एवं तदेव उक्तं खलु, पक्षे तद्भवेत्, पक्षसत्त्वं। तत् पक्षसत्त्वमेव पक्षधर्मः इत्युच्यते। पक्षे धर्मः, पक्षधर्मः, तत्त्वं तद्भावः एव पक्षधर्मता। पक्षधर्मत्वं नपुंसकलिङ्गे, पक्षधर्मता इति स्त्रीलिङ्गे। तावदेव पक्ष धर्मरूपेण भवेत् हेतुः, तदेव पक्षसत्त्वम् इत्येवं रूपेण उक्तं। नाम कोऽर्थः? पर्वतः पक्षः, तस्य धर्मः भवेत् हेतुः, नाम तत्र दृश्यमानः भवेत्। नाम पर्वतेन सह हेतोः धूमस्य सम्बन्धः भवेत्। तदानीमेव तत्र वह्नेः साध्यरूपेण साधयितुं प्रवृत्तिः उदेति इत्यर्थः। एवञ्च पक्षसत्त्वं, विपक्ष असत्त्वम् इत्यादि यद् रूपं वर्तते, तन् मूलभूतं स्वरूपम् इति चेत् व्याप्तिः एवं पक्षधर्मता च। एतत् हेतोः रूपद्वयम् इति, लिङ्गस्य रूपद्वयं नाम स्वरूपम् इत्यर्थः। तदेव पञ्चरूपरूपेण वक्तव्यं चेत् तदानीं पक्षसत्त्वं, विपक्ष असत्त्वम्, असत्प्रतिपक्षितत्वम्, अबाधितत्वम्, अबाधित विषयत्वम्, एवञ्च तत्र सपक्षसत्वं, पक्षसत्वं, सपक्षसत्वमपि एकं। विपक्ष असत्त्वम् इत्यनेन सह सपक्षे भवेदित्येकम् इत्येतदपि। सपक्षः निश्चितसाध्यवान्, विपक्षः निश्चितसाध्याभाववान्। सपक्षः एव उदाहरणं भवति, यथा महानसः तत्र भवेत्। तत्र अस्ति चेदेव व्याप्तिः सिद्धा भवति लिङ्गस्य हेतोः। अतः इदानीं पक्षधर्मता एव पक्षसत्त्वं, सपक्षः नाम दृष्टान्तः, दृष्टान्ते विद्यमानत्वं हेतोः स्वरूपं द्वितीयं, तृतीयं स्वरूपं विपक्षे न भवेत्, नाम महाह्रदादिषु
जलह्रदादिषु तत् न भवेत् अविद्यमानत्वं विपक्षात् व्यावृत्तिः विपक्षा असत्त्वम् इत्यतः एवं हेतोः प्रतिपक्षः न भवेत् हेतुः हेतुना साध्यते तदानीं हेतोः एव अन्येन हेतुना साध्य अभावः साध्यते अहं पर्वते वह्निं साधयितुं प्रवृत्तः धूमरूपेण हेतुना तदानीं भवान् आगत्य पर्वते वह्नि अभावं साधयितुं प्रवृत्तः अन्येन केनापि हेतुना तदानीं भवान् प्रतिपक्षी यावत्पर्यन्तं प्रतिपक्षो भवति तावत्पर्यन्तं पक्षः न साधयितुं शक्यः न साध्यः भवति नाम प्रतिपक्षसत्त्वेनैव पक्षः दुर्बलः भवति अतः परन्तु प्रतिपक्षः कः कस्य कृते इति चेत् परस्परं यावत्पर्यन्तं भवत्कृते प्रतिपक्षो नास्ति तावत्पर्यन्तं भवान् प्रबलः यावत्पर्यन्तं मत्कृते प्रतिपक्षो नास्ति तावत्पर्यन्तम् अहं प्रबलः इत्यर्थः एवं हेतोः कृते प्रतिपक्षः अपि न भवेत् असत् पश्यन्तु एतावत्पर्यन्तं सत्त्वं तत्र पक्षसत्त्वं सपक्षसत्त्वम् इत्युक्तम् इदानीम् असत् प्रतिपक्षितत्वं प्रतिपक्षः न सत् न भवेदित्यर्थः तदपि एकं हेतोः स्वरूपं तृतीयम् अबाधितविषयत्वं बाधः न भवेत् बाधः कथम् इति चेत् अहं हेतुना वह्निं साधयितुं प्रवृत्तः परन्तु कश्चित् अथवा अहमेव किञ्चित् पूर्वं तत्स्थानादेव आगतवान् प्रत्यक्षेणैव दृष्टवान् तत्र वह्निः नास्ति तदानीं बाधः नाम प्रबलेन प्रमाणेन पश्यन्तु अनुमानं प्रमाणम् अनुमानापेक्षयापि प्रबलं प्रमाणं प्रत्यक्षं तर्हि प्रबलेन प्रत्यक्षाख्येन प्रमाणेन वह्निः अभावः यत्र सिद्धः तदानीं वह्निः धूमेन साधयितुं न योग्यो भवति किमर्थमिति चेत् प्रत्यक्षेणैव वह्निभावः अवगतः अतः तदानीं वदति भवता धूमेन वह्निः साधयितुं न शक्यते यतोहि अहं तस्मादेव आगतवान् तत्र तु नास्ति एव वह्निः तर्हि धूमः दृश्यते खलु धूमः न स्यात् सः धूमस् इत्येवं रूपेण उच्यते खलु नाम हिमः इति प्रातःकालसमये तदानीम् एवं रूपेण ज्ञायते तद्वेगेनापि कदाचित् गच्छति इतस्ततः अपि आयाति तदालोक्य भवता भ्रान्तिः प्राप्ता स्यात् इत्येवं रूपेणैव वदति तदानीं प्रबलेन प्रमाणेन वह्नि अभावः यदि नाम साध्याभावः निश्चितः पक्षे तदानीम् अनेन हेतुना नाम अनुमानप्रमाणेन हेतुना तत्र साध्यस्य साधनार्थं प्रवृत्तिः न भवितुमर्हति अतः बाधः न भवेत् नाम अबाधः स्यात् तदेव वदति अबाधितविषयत्वम् एकम् असत्प्रतिपक्षितत्वम् अपरम् अबाधितविषयत्वं तत्पूर्वं विपक्षाद्व्यावृत्तिः तत्पूर्वं सपक्षसत्त्वं तत्पूर्वं पक्षसत्त्वम् एवञ्च पक्षसत्त्वं सपक्षसत्त्वं विपक्षाद्व्यावृत्तिः असत्प्रतिपक्षितत्वम् अबाधितत्वम् अबाधितविषयत्वम् इति हेतोः रूपपञ्चकम् एतादृशरूपपञ्चकं यत्र सः सद्धेतुः तेन हेतुना साध्यस्य साधनं शक्यम् इत्येवं रूपेण हेतोः पञ्चरूपाण्यपि वर्तन्ते इत्येवं रूपेण अत्र उपपादयति पक्षधर्मत्वं सपक्षे सत्त्वं विपक्षाद्व्यावृत्तिः अबाध्यविषयत्वम् असत्प्रतिपक्षितत्वं चेति इति तर्हि कः पक्षः कः पक्षः तर्हि
यत्र साध्यः साध्यते सः पक्षः साध्यः साध्यते इति चेत् कोऽर्थः यत् साधयितुम् इष्यते यत्र सः पक्षः तदेव साधयितुम् इच्छा शिषाधयिषा शिषाधयिषा यत्र सः पक्षः साधयितुम् इच्छा कस्य धर्मस्य तदानीं पक्षः धर्मी भवति धर्मः यत्र वर्तते सः धर्मी शिषाधयिषितधर्मः साध्यः सः यत्र अस्ति सः पक्षः शिषाधयिषितं शिषाधयिषितुं शिषा साधयितुम् इष्टम् इत्यर्थः साधयितुम् इष्टः साध्यः वह्निः साधयितुम् इष्टस्य शिषाधयिषितस्य वृत्तिः यत्र भवति सः पक्षः शिषाधयिषितधर्मी शिषाधयिषितः धर्मः शिषाधयिषितस्य धर्मस्य यत्र वृत्तित्वं सः धर्मी आश्रयः सः पक्षः तदेव स्पष्टयति यत्र साध्यः वर्तते स एव पक्षः तस्य साध्यः कः इति चेत् शिषाधयिषितधर्मः साधयितुमिष्टः धर्मः यतोहि धूमः अपि धर्मः पक्षस्य परन्तु वह्निः अपि धर्मः वह्निः शिषाधयिषितधर्मः अतः हेतोः अपेक्षया विद्यमानं भेदं साध्ये दर्शयितुं शिषाधयिषितः साधयितुम् इष्टः कः वह्निः सः धर्मरूपेण यत्र वर्तते सः धर्मी स एव पक्षः इत्यर्थः शिषाधयिषितधर्मी पक्षः यथा अग्निमत्वादिसाधने पर्वतादिः उदाहरणं ददाति अग्निमत्वं साध्यते नाम वह्निः साध्यते अग्निः साध्यते तदानीं पर्वतः पक्षः इत्यर्थः शिषाधयिषितधर्मी धर्मवान् सः पक्षः पर्वतादिः इति सपक्षः कः यत्र हेतुः निश्चितः तदेव वदति शिषाधयिषितधर्म पश्यन्तु शिषाधयिषितधर्मसजातीयधर्मवान् सपक्षः शिषाधयिषितधर्मः वह्निः तत्सजातीयधर्मः नाम वह्निरेव निश्चितः महानसाधौ यत् तत् सजातीय नाम वह्निः समानजातीय तत्र तु पर्वतवह्निः तत्र तु महानसवह्निः अन्यत्र तु यज्ञशालावह्निः परन्तु तेषु सर्वेष्वपि सजातीयत्वं वर्तते समानजातीयत्वं वह्नित्वम् यत् शिषाधयिषितो योऽयं धर्म शिषाधयिषितः योऽयं धर्मः साध्यः वह्निः तत्र विद्यमानः यः जातिविशेषः वह्नित्वं तत्सजातीयवह्नित्वरूपजातिमान् कः महानसे वह्निः एवं यज्ञशालायां वह्निः तादृशजातिमान् वह्निमान् वह्नित्ववान् वह्निः यत्र अस्ति सः सपक्षः तदेव वदति शिषाधयिषितधर्मसजातीयधर्मवान् सपक्षः शिषाधयिषितधर्मे यो धर्मोऽस्ति वह्नित्वं तत्सजातीयधर्मः यत्र भवति वह्नित्ववान् धर्मः यत्र भवति वह्निः सः कुत्र अस्ति महानसे वर्तते इत्यर्थः यथा महानसादिः साध्य
तज्जातीय शून्य विपक्ष साध्य वह तज्जातीय वह्नित्ववान् नाम महानस महानस वह्नि पर्वतवह्नि नाम यज्ञशालावह्नि चत्वरवह्नि सह तत्सजातीय वह्नित्वधर्म वह्नित्ववान् वह्नि यत्र न भवति नाम पर्वतीय वह्निरपि न भवेत् महानसीय वह्निरपि न भवेत् चत्वरीय वह्निरपि न भवेत् कुत्र नास्ति जलकृते नास्ति अतः जलकृतयः शून्यवान् तत् सजातीय धर्म शून्यवान् इत्यर्थः धर्मशून्यः कः जलकृतः अतः जलकृतः विपक्षः इत्येवं रूपेण उच्यते इति यथा तैर्लक्षणम् उक्तं निश्चितसाध्यवान् निश्चितसाध्याभाववान् इति तस्यैव रूपान्तरेण उपपादनं यत् शिषाधैषितधर्म सजातीयधर्मवान् शिषाधैषितधर्म सजातीय तज् सजातीय शून्यः इत्यर्थः यथा महाकृतादिः एवं बाधितविषयत्वं प्रबलप्रमाणेन पक्षेत् निश्चितसाध्य अभावव्यापकत्वं पश्यतु निश्चितसाध्य अभाववत्वं बाधितविषयत्वम् अन्येन प्रत्यक्षेण प्रमाणेन अनुमानापेक्षया प्रत्यक्षस्य प्रबलत्वात् प्रबलेन प्रमाणेन साध्य अभावः तत्र निश्चितः कुत्र पर्वते एव केन प्रमाणेन प्रत्यक्षेण तदानीं बाधो जायते इत्यर्थः कदाचित् वदामः एव खलु तत्र वर्तते न न अहं तु दृष्ट्वैव आगतवान् सः अनुमाय वक्तुं न शक्यते किमिति ह्यः तत्र आसीत् अद्यापि तत्रैव भवेत् गच्छ स्वीकृत्य आहर इत्येवं रूपेण वदति स्वीकृत्य उपादाय आगच्छ इति वदति चेत् तदानीं न इदानीमहं तस्मादेव आगतवान् तत्र नास्ति इति वदति कथम् अहं प्रत्यक्षेणैव दृष्टवान् प्रत्यक्षेण दृष्टम् अनुमानेन ऊहेन ह्यः आसीत् अतः अद्यापि भवेदेव इत्येवं रूपेण अनुमानेन साधयितुं न शक्यते प्रबलेन प्रमाणेन बाधस्य सत्त्वात् अतः यत्र येन हेतुना अनुमानं क्रियते तदानीं हेतौ बाधः न भवेत् नाम अबाधितविषयत्वं भवेदित्यर्थः इति यथा महाह्रदः यथा महाह्रदः अग्निमान् इत्यादिः जलह्रदः अग्निमान् इति वदति चेत् कोऽपि न स्वीकरोति किमर्थमिति चेत् प्रत्यक्षेणैव पूर्वमेव अनुभूतं स्थानं तत् किमिति महाह्रदे वह्निः न भवत्येव इति कथं प्रत्यक्षेणैव अवगतम् इत्यर्थः इति सा तदभाववत्त्वम् अबाधितविषयत्वं नाम बाधः न भवेत् तदानीम् अबाधितविषयत्वम् इत्यर्थः समबलते असत्प्रतिपक्षत्वं तत्र प्रतिपक्ष अभावः समबलतया प्रतीयमानप्रमाण उपरोधाभावः प्रमाणस्य उपरोधः प्रतिबन्धः इत्यर्थः सः न भवेत् भवान् प्रमाणरूपेण हेतुं धूमरूपेण वदति धूमः प्रमाणं हेतुः तदानीं समबलरूपेण अहमपि तत्र अन्यं हेतुं वदामि तदानीं प्रमाणस्य उपरोधो भवति प्रतिबन्धो भवति उपरोधो न भवति चेत् प्रतिपक्षो नास्ति नाम कोऽर्थः उपरोधः प्रतिबन्धः नास्ति चेत् तदानीं भवता प्रोक्तः प्रमाणविशेषः अपि दुर्बलो भवति अतः समबलतया प्रतीयमान प्रमाण उपरोधः अस्ति चेत् प्रतिपक्षोऽस्ति सत्प्रतिपक्षत्वम् उपरोध अभावः इति चेत् असत्प्रतिपक्षत्वम् इत्येवं रूपेण अत्र समबलतया प्रतीयमान प्रमाण उपरोध अभावः एव असत्प्रतिपक्षत्वं सन् प्रतिपक्षः यस्य सः असत्प्रतिपक्षः न सत्प्रतिपक्षः असत्प्रतिपक्षः इत्यर्थः असत्प्रतिपक्षत्वं हेतोः स्वरूपं हेत्वन्तरम् अन्यः हेतुः अस्ति समबलत्वेन रूपेण किं साधयितुम् एतत्तु साध्यं साधयितुं तत् साध्याभावं साधयितुं यदि साध्याभावः साध्यः
तदानीं साध्या भावा भावः नाम साध्यः एव तत प्रतिपक्षो भवति। अतः सत्प्रतिपक्षे परस्परं दोषः यावत्पर्यन्तं प्रतिपक्षरूपेण एतद् भवति तावत्पर्यन्तं एतन्न सिद्ध्यति, यावत्पर्यन्तं प्रतिपक्षरूपेण साध्यो भवति तावत्पर्यन्तं साध्य साध्याभावः न सिद्धो भवति इत्यर्थः इति। एवं रूपेण व्याप्यस्य स्वरूपं तत्र भेदञ्च नाम पञ्चरूपोपपन्नत्वञ्च उपपाद्य इदानीं तत्तत्तादृशं व्याप्यं पञ्चरूपोपपन्नं व्याप्यं द्विविधं भवति इत्येवं रूपेण दर्शयति। किमिति? अन्वयव्याप्यं व्यतिरेकव्याप्यम् इति। स्पष्टं व्याप्तिः एव द्विविधा, अतः व्याप्यः द्विविधः भवेदेव। अन्वयव्याप्तिः एवञ्च व्यतिरेकव्याप्तिः इत्यस्ति यत् क्षम्यताम् अन्वयव्यतिरेकव्याप्तिः एवञ्च केवलान्वयव्याप्तिः इत्यस्ति, अन्वयव्याप्तिः अन्वयव्यतिरेकव्याप्तिः इत्येवं रूपेण वर्तते। अन्वयव्यतिरेकव्याप्तिः पूर्वमेव दर्शिता, पर्वतो वह्निमान् धूमान् इत्यत्र, यत्र यत्र धूमः तत्र तत्र वह्निः यथा महानसः, यत्र यत्र वह्न्यभावः तत्र तत्र धूमाभावः यथा महाह्रदः इत्येवं रूपेण अन्वयव्याप्तिः साधनद्वारा भवति, व्यतिरेकव्याप्तिः साध्या अभावद्वारा भवति। अन्वयव्याप्तिः विधिरूपेण भवति, व्यतिरेकव्याप्तिः निषेधरूपेण भवति इत्येतादृशं तु दर्शितमेव आसीत्। इदानीम् अपरम् एकं वदति, कुत्रचित् हेतोः केवलम् अन्वयव्याप्तिरेव भवति। कुतः इति चेत् व्यतिरेकः सिद्धः नास्ति, अभावः सिद्धः नास्ति, न भवितुमर्हति। यथा प्रमेयाभावः साध्यो भवति चेत् यत्र यत्र प्रमेयाभावः इति वक्तव्यं, प्रमेयाभावः नास्त्येव, यतोहि सर्वं प्रमेयमेव, कुत्रापि प्रमेयाभावाः भवितुमेव नार्हति। तत्प्रमेयन्नास्ति एतत् प्रमेयन्नास्ति इति वक्तुं शक्यते, सामान्यरूपेण प्रमेयाभावस्तु भवितुमेव नार्हति। अभिधेयाभावः अपि न भवति, सर्वम् अभिधेयम्, किमपि अभिधातुं योग्यं नास्ति इति जगति तदेव नास्त्येव। भवान् न जानाति तद्वस्तुनः अभिधानम्, अथवा अहं न जानामि एतद्वस्तुनः अभिधानम् इति भवितुमर्हति, परन्तु अभिधेयमेव न इति तु सर्वथा कथमपि अस्माभिः उपपादयितुं न शक्यते। अतः अभिधेय अभावः अपि न सिद्ध्यति, तत्सर्वं केवलम् अन्वयः एव, व्यतिरेकः नास्ति तस्य कृते, नाम अभावो नास्ति इत्यर्थः इति। तदेव अत्र तदानीं केवल अन्वयव्याप्तिरेव यस्य हेतोः भवति, सः हेतुः केवलान्वयी हेतुः। यस्य हेतोः अन्वयव्याप्तिः एवं व्यतिरेकव्याप्तिः, नाम भावरूपाव्याप्तिः एवम् अभावरूपाव्याप्तिः, विधिरूपाव्याप्तिः एवं निषेधरूपाव्याप्तिः इति उभयं सिद्धं भवति, तद् व्याप्यम् अन्वयव्यतिरेकिव्याप्यम्। यस्य केवलम् अन्वयव्याप्तिरेव सिद्धं भवति, तद्व्याप्यं केवल अन्वयव्याप्यम् इत्येवं रूपेण आपाततः वयं तयोः स्वरूपम् अवगन्तुं शक्नुमः। तदाधारेण इमां पङ्क्तिम् आलोकयामः। एवं भूतं व्याप्यं द्विविधम् अन्वयव्यतिरेकि केवलान्वयि भेदात्। पूर्वोक्त पञ्चरूपोपपन्नं व्याप्यम् अन्वयव्यतिरेकि यथा पर्वतोऽग्निमहान् धूमवत्वात्, यो यो धूमवान् स स वह्निमान् यथा महानसः, यो अनग्निः स निर्धूमः यथा जलाह्रदः। तादृशमेव विपक्षरहितं व्याप्यं केवलान्वयि यथा ब्रह्मशब्दवाच्यं ब्रह्म, शब्दवाच्यं वस्तुत्वात् घटवत्, विपक्षाभावात् केवलान्वयी।
साधारण रूपेण सहज रूपेण तदीय स्वरूप उक्त्वा अस्मत्कृते परिचायते। एवं भूतं व्याप्यं द्विविधं पञ्चरूपोपपन्नं यत् पूर्वं प्रोक्तं यस्य च हेतोः व्याप्तिः पक्षधर्मता इत्येवं रूपेण रूपद्वयं वर्तते इत्यपि प्रतिपादितं तत्तादृशं व्याप्यं द्विविधं अन्वयव्यतिरेकी केवलान्वयी इति। अन्वयव्यतिरेकः अस्य अस्ति इति अन्वयव्यतिरेकी केवलान्वयः नव केवलान्वयव्याप्तिः अस्य अस्ति इति केवलान्वयी त किं तत् लिङ्गम् इत्यर्थः। अन्वयं व्यतिरेकि लिङ्गं केवलान्वयिलिङ्गम् इति। अन्वयं व्यतिरेकि लिङ्गं तु पूर्वमेव प्रोक्तं पर्वतो वह्निमान् धूमादित्यत धूमः अन्वयं व्यतिरेकि लिङ्गं नाम कोऽर्थः धूमस्य कृते अन्वयव्याप्तिः व्यतिरेकव्याप्तिः इति एतदुभयमपि सिद्धं भवति। पूर्वोक्तं लिङ्गम् अन्वयव्यतिरेकिलिङ्गम् इत्युक्तत्वात् पूर्वं किमुक्तं हेतोः रूपपञ्चकं प्रोक्तं नाम कोऽर्थः यस्य हेतोः रूपपञ्चकं सिद्धं भवति तद्धेतुः सः हेतुः अन्वयव्यतिरेकि हेतुः स्पष्ट इति। पूर्वोक्तं पश्यन्तु पूर्वोक्त पञ्चरूपोपपन्नं व्याप्यम् अन्वयव्यतिरेकि पूर्वोक्तं पञ्चरूपोपपन्नं यद्लिङ्गं वर्तते व्याप्यं वर्तते तदेव अन्वयव्यतिरेकि नाम कोऽर्थः यस्य हेतोः पञ्चरूपाणि सिद्धानि भवन्ति तत् अन्वयव्यतिरेकि लिङ्गम् इत्यर्थः। पक्षसत्त्वं सपक्षसत्त्वं विपक्ष असत्त्वम् असत्प्रतिपक्षत्वम् अबाधितविषयत्वम् अबाधितत्वम् इति पञ्चरूपाण्यपि यस्य सिद्धं भवति। इदानीं हेतोः धूमस्य पञ्चरूपमपि सिद्धं पक्षे अस्ति सपक्षे महानसे अपि वर्तते विपक्षे जलकृते नास्ति तत्कृते प्रतिपक्षोऽपि नास्ति नाम अन्यः हेतुः तस्य अभावन् वह्नेः अभावं न साधयति प्रतिपक्षो नास्ति अन्येन प्रमाणेन प्रबलेन साध्य अभावः अपि न साध्यते तत्र अतः बाधोऽपि नास्ति एवञ्च अबाधितविषयत्वम् इत्याकारकं पञ्चरूपमपि तत्र वर्तते इति कृत्वा तद्हेतुः अन्वयव्यतिरेकि हेतुः। तदेव वदति पर्वतो अग्निमान् धूमवत्वात् पर्वतो वह्निमान् धूमवत्वात् यो यो धूमवान् सः वह्निमान् यथा महानसः यः यः न वह्निमान् सः सः निर्धूमः यथा जलकृतः। पक्षसत्त्वमपि आगतं विपक्ष असत्त्वमपि आगतं रूपत्रयमभूत् एवम् अन्यद्रूपद्वयम् असत्प्रतिपक्षत्वं प्रतिपक्षो नास्ति साध्याभावः अन्येन केनापि प्रमाणेन न साध्यते अतः अबाधितविषयत्वमपि नास्ति बाधितविषयत्वमपि नास्ति इति अबाधितविषयत्वमपि आगतम् इति। अतः तदेव वदति तादृशमेव एतादृशमेव पूर्वं प्रोक्तमेव रूपपञ्चकयुक्तमेव परन्तु तत्र एकं रूपं न भवति किं रूपं विपक्षासत्त्वं न भवति नाम विपक्षे भवति विपक्षे भवति चेत् तदानीं तत् केवलान्वये तादृशमेव विपक्षरहितं व्याप्यं केवलान्वये यस्य कृते विपक्षः एव न सिद्धो भवति विपक्षाद् व्यावृत्तिः वक्तव्यं चेत् विपक्षः सिद्धो भवेत् खलु जलह्रदे नास्ति इति वक्तव्यं चेत् जलह्रदः सिद्धो भवेत् यस्य कृते विरुद्धः पक्षः एव नास्ति नाम स अभाववान् पक्षः एव नास्ति नाम यस्य अभावः एव न सिद्ध्यति इत्यर्थः। तदानीं विपक्ष रहितं विपक्षो न भवति चेत् विपक्षाद्व्यावृत्तिः वक्तुं न शक्यते पूर्वपूर्वपदार्थानाम् असिद्ध उत्तरोत्तरपदार्थ असिद्धिः अतः विपक्षरहितत्वं वक्तुं न शक्यते विपक्षाभावात् तदानीं सः
रूपचतुष्टययुक्तमेव भवति, रूपपञ्चकयुक्तं न भवति। अतः केवलान्वयी चतुरूपोपपन्नं रूपचतुष्टययुक्तम् इत्यर्थः। तत्कृते उदाहरणं ददाति, यथा ब्रह्म, ब्रह्म इति चेत् परं ब्रह्म, तत् शब्दवाच्यं सत्यं, ब्रह्मशब्देन वाच्यं खलु। इदानीं पक्षः कः? ब्रह्म। तत्र किं साध्यते? शब्दवाच्यत्वं साध्यते। हेतुः कः? वस्तुत्वात्। यद्यद्वस्तु तत्सर्वं शब्दवाच्यं, ब्रह्मापि एकं वस्तु, अतः तदपि शब्दवाच्यं। यत्र यत्र वस्तुत्वं तत्र तत्र शब्दवाच्यत्वं। यथा घटः अस्त्येव खलु, अतः व्याप्तिः सिद्धा भवति। यत्र यत्र वस्तुत्वं तत्र तत्र शब्दवाच्यत्वं। यथा घटः, अत्र पक्षः कः? ब्रह्म। तत्र हेतुः अस्ति कः? वस्तुत्वं। पक्षसत्वम् आगतं, सपक्षः कः? निश्चितसाध्यवान्। साध्यः कः? शब्दवाच्यत्वं। शब्दवाच्यत्वं कुत्र निश्चितं? घटे। तत्रापि वस्तुत्वं वर्तते, हेतुः सपक्षसत्वम् अभूत्। इदानीं विपक्षः कः? निश्चितसाध्य अभाववान्, यत्र साध्य अभावः निश्चितः। साध्यः कः अत्र? शब्दवाच्यत्वं। शब्दवाच्यत्व अभावः कुत्र निश्चितः? कुत्रापि नास्ति। शब्दवाच्यत्वं भवितुमर्हति, शब्दवाच्यत्व अभावः कुत्रापि न भवति। परन्तु शब्दवाच्यत्वाभावः कुत्रापि न भवितुमर्हति सर्वथा। अतः साध्याभावः इत्येतत् यदुच्यते तत् कुत्रापि न भवितुमर्हति। विपक्षः एव न सिद्धः, विपक्षाद् व्यावृत्तिः कथमुच्यते? न वक्तुमेव शक्यते। अतः एतत् चतुरूपोपपन्नं विपक्षाभावात् केवलान्वयी, चतुरूपोपपन्नम् केवलान्वयी हेतुः इति चेत् रूपचतुष्टयुक्तं नाम विपक्षस्यैव अभावात् विपक्षाद्व्यावृत्तिः न सिद्ध्यति। यद्यपि प्रतिपक्षो न स्यात् ब्रह्मशब्दवाच्यत्वम् इति वक्तुं, शब्दवाच्यत्वाभावसाधनार्थं ब्रह्मणि अन्यः हेतुः न स्यात्, अतः विपक्षाद्व्यावृत्तिः नास्ति। एवं बाधोऽपि न स्यात्, ब्रह्मणि शब्दवाच्यत्वं प्रत्यक्षेण वा केनापि गृहीतं वा, शब्दवाच्यत्व अभावः न, अतः प्रबलप्रमाणेन साध्य अभावः अपि तत्र न निश्चितः, अतः अबाधितविषयत्वमपि नास्ति। यत् बाधितविषयत्वमपि नास्ति, अबाधितविषयत्वमेव वर्तते। असत्प्रतिपक्षत्वमपि अस्ति, अबाधितविषयत्वमपि अस्ति, पक्षसत्वमपि अस्ति, सपक्षसत्वमपि अस्ति, परन्तु विपक्षस्यैव अभावात् विपक्ष असत्त्वं विपक्षाद्व्यावृत्तिः न सिद्धा भवति इत्यर्थः। अतः यदा चतुरूपोपपन्नम् इति केवलव्यतिरेकिणी साध्य अप्रसिद्धेः, केवलव्यतिरेकिणी साध्यमेव न सिद्ध्यति, नाम ब्रह्मशब्दवाच्यत्वं शब्दवाच्यत्व अभावः एव न सिद्ध्यति। साध्य अप्रसिद्धेः तद्व्यतिरेकव्याप्तिः दुर्ग्रह। साध्यमेव शब्दवाच्यत्व, यत्र यत्र वस्तुत्वं तत्र तत्र शब्दवाच्यत्वं, यत्र यत्र शब्दवाच्यत्वाभावः न सिद्ध्यति तत्र तत्र वस्तुत्वाभावः इति कथमुच्यते? न वक्तुमेव शक्यते। अतः वदति साध्याभाव साध्याप्रसिद्धेः इति न वक्तव्यं, साध्याभाव अप्रसिद्धेः तद्व्यतिरेकव्याप्तिः दुर्ग्रह। साध्य अभावः इति लिखन्तु तत्र अनन्तरम्। अतः केवलव्यतिरेकिनिरासः, अतः साध्याभावः एव न सिद्ध्यति, अतः केवलव्यतिरेकी वक्तुमेव न शक्यते। व्यतिरेकव्याप्तिः एव न, केवलव्यतिरेकी इति वक्तुमेव न शक्यते। अतः केवलव्यतिरेकिनिरासः, केवलान्वयिनि अन्वयव्यतिरेकिणि च अत्यन्त
अतीन्द्रियार्थगोचरता अपि निरस्ता। पश्यतु केवलान्वयी वा भवतु केवलव्यतिरेकी वा भवतु व्याप्तिः वक्तव्या तत्रापि अतीन्द्रियार्थस्य अन्वयव्याप्तिः अत्यन्त अतीन्द्रियार्थस्य अन्वयव्याप्तिः अत्यन्त अतीन्द्रियार्थस्य व्यतिरेकव्याप्तिः तदपि अस्माभिः नाङ्गीक्रियते। यदा इन्द्रियकं तस्यैव अन्वयव्याप्तिः व्यतिरेकव्याप्तिः शक्या। यत् सर्वथा ऐन्द्रियकमेव न तत्कृते अन्वयव्याप्तिः व्यतिरेकव्याप्तिः न वक्तुं शक्यते। यथा इदानीं परमात्मा परमात्मनः साधनार्थम् अनुमानेनैव वयं साधयामः। यदि ईश्वरः इत्येवं रूपेण अस्ति सः ईश्वरः अनुमानेन साध्यते। कथं व्याप्तेः सत्त्वात् कथं व्याप्तिः विद्यते पश्यन्तु। तत्र अङ्कुरम् उत्पन्नम् अङ्कुरं बीजात् भवति बीजात् भवति चेदपि सहकारिसहयोगः अस्ति चेदपि कश्चन कर्तुः सम्बन्धः नास्ति चेत् बीजात् अङ्कुरं नोत्पद्यते। वयं कर्तारः न भवितुमर्हामः अतः कश्चित् कर्ता तत्र सिद्ध्यति स च कर्ता अन्यः कश्चित् योऽयं परमपुरुषः इत्येवं रूपेण निगद्यते इति वदति। तदानीं सः परमपुरुषः आत्मा परमात्मा इन्द्रियगोचरः नास्ति अत्यन्त अतीन्द्रियगोचरस्य तस्य अन्वयव्याप्तिः अथवा व्यतिरेकव्या वक्तव्यं चेत् यत्र यत्र कर्ता तत्र तत्रैव कार्यं कर्तृभावे कार्याभावः कार्यस्य दर्शनात् कश्चन कर्ता तत्र भवेदेव इति अनुमीयते। तदानीं यत्र यत्र कर्ता इति चेत् अस्मासु कुलालादिषु वक्तुं शक्यते कुलालकुविन्दादिषु। परन्तु यत्र यत्र कर्ता इत्येवं रूपेण ईश्वरम् उद्दिश्य वक्तुं न शक्यते यतोहि सः अत्यन्त अतीन्द्रियार्थः। अनुमानेनापि किं साध्यते इति चेत् एकम् ऐन्द्रियकम् अर्थं यद्वर्तते धूमं तदुपादाय वह्निरूपं साध्यं साध्यते साध्यः साध्यते यः साध्यः वह्निः सः ऐन्द्रियकः वह्निः ऐन्द्रियकः अतः ऐन्द्रियकस्य नाम इन्द्रियेण ज्ञातुं योग्यस्य वह्नेः एव साधनं धूमरूपेण हेतुना क्रियते। अत्र तु ऐन्द्रियकः नास्ति आत्मा जीव परमात्मा तं हेतुना कार्यरूपेण हेतुना साध्यते चेत् तत् अत्यन्त अतीन्द्रियार्थस्य साधनं तत् अस्माभिः नाङ्गीक्रियते। अतः अनुमानेन ईश्वरः न साध्यः आत्मा न साध्यः कथमपि अत्यन्त अतीन्द्रियार्थस्य साध्यरूपेण अनङ्गीकारात् इत्यर्थः। अत्यन्त अतीन्द्रियार्थस्य साधनं भवितुमर्हति चेत् शब्दवाच्यत्वाभावमपि साधयितुं शक्यते अत्यन्तमतीन्द्रियं न भवितुमेव सिद्धमेव न भवति। अतः अत्यन्त अतीन्द्रियार्थस्य कथमपि अनुमानेन साधयितुं न शक्यते। अतः आत्मा परमात्मा सः ईश्वरः अनुमानेन साध्यो नास्ति। तर्हि केन यत् शब्देन इति अग्रे प्रतिपाद्यते। तदर्थं मूलभूतं यत्तत्त्वम् अत्यन्त अतीन्द्रियार्थसाधनत्वं नाङ्गीक्रियते इति अनुमानस्य तादृशं सामर्थ्यं नास्ति इत्याकारकम् अर्थतत्त्वम् अत्र उपपादितम् इत्यर्थः। केवलान्वयिनि अन्वयव्यतिरेकिणि च उभयं लिङ्गम् उभयमपि परन्तु तल्लिङ्गं कथमपि अत्यन्त अतीन्द्रियार्थं न साधयति। अतः सा
निरस्ता अत्यंत अतीन्द्रियार्थ गोचरता अस्माभिः नांगीकृता एव इत्यतः इति। अतः ईश्वरः नैयायिकैरुक्तरीत्या अनुमानेन साध्यः न भवितुमर्हति इत्यतः। तदनुमानबोधकवाक्यम् अन्ये कुत्र अस्ति अग्रे? अग्रे स्वार्थानुमानं परार्थानुमानम् इत्येवं रूपेण अनुमानस्य द्वैविध्यं निरूपयति, तत् अग्रिमे वर्गे आलोकयामः। कंप्यूटर